ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते।
ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते।
ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते। ॐ हं पवननन्दनाय रामदूताय त्र्यम्बकं पंचमुखाय श्रीमहावीराय धनं प्रदाय च नमोऽस्तुते।